గోవింద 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 मयि मेधाम् मेधाम् मयि मयि मेधाम् मयि मयि मेधाम् मयि मयि मेधाम् मयि मेधाम् मयि मयि मेधाम् मेधाम् मयि प्रजाम् प्रजाम् मयि मेधाम् मेधाम् मयि प्रजाम् मयि प्रजाम् प्रजाम् मयि मयि प्रजाम् मयि मयि प्रजाम् मयि मयि प्रजाम् मयि
प्रजां मयि मयि प्रजां प्रजां मय्यग्निरग्निर्मयि प्रजां प्रजां मय्यग्निः प्रजामिति प्राजां मय्यग्निरग्निर्मयि मय्यग्निस्तेजस्तेजोऽग्निर्मयि मय्यग्निस्तेजः अग्निस्तेजस्तेजोऽग्निरग्निस्तेजो दधातु दधातु तेजोऽग्निरग्निस्तेजो दधातु तेजो दधातु दधातु तेजस्तेजो दधातु मयि मयि दधातु तेजस्तेजो दधातु मयि दधातु मयि मयि दधातु दधातु मयि मेधां मेधां मयि दधातु दधातु मयि मेधां मयि मेधां मेधां मयि मयि मेधां मयि मयि मेधां मयि मयि मेधां मयि मेधां मयि मयि मेधां मेधां मयि प्रजां प्रजां मयि मेधां मेधां मयि प्रजां मयि प्रजां प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि प्रजां मयि मयि प्रजां प्रजां मयीन्द्र इन्द्रो मयि प्रजां प्रजां मयीन्द्रः प्रजामिति प्राजां मयीन्द्र इन्द्रो मयि मयीन्द्र इन्द्रियमिन्द्रियमिन्द्रो मयि मयीन्द्र इन्द्रियम् इन्द्र इन्द्रियमिन्द्रियमिन्द्र इन्द्र इन्द्रियं दधातु दधात्विन्द्रियमिन्द्र इन्द्र इन्द्रियं दधातु इन्द्रियं दधातु दधात्विन्द्रियमिन्द्रियं दधातु मयि मयि दधात्विन्द्रियमिन्द्रियं दधातु मयि दधातु मयि मयि दधातु दधातु मयि मेधां मेधां मयि दधातु दधातु मयि मेधां मयि मेधां मेधां मयि मयि मेधां मयि मयि मेधां मयि मयि मेधां मयि मेधां मयि मयि मेधां मेधां मयि प्रजां प्रजां मयि मेधां मेधां मयि प्रजां मयि प्रजां प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि मयि प्रजां मयि प्रजां मयि मयि प्रजां प्रजां मयि सूर्यः सूर्यो मयि प्रजां प्रजां मयि सूर्यः प्रजामिति प्राजां मयि सूर्यः सूर्यो मयि मयि सूर्यो भ्राजो भ्राजः सूर्यो मयि मयि सूर्यो भ्राजः सूर्यो भ्राजो भ्राजः सूर्यः सूर्यो भ्राजो दधातु दधातु भ्राजः सूर्यः सूर्यो भ्राजो दधातु भ्राजो दधातु दधातु भ्राजो भ्राजो दधातु दधात्विति दधातु शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
ॐ